આપ સૌને મારા જય શ્રી કૃષ્ણ યુટ્યુબ ચેનલ વ્રતકથાઓમાં આપનું સ્વાગત છે આજે આપણે આ વિડીયોમાં સાંભળવાના છીએ સાંઈ બાબા અષ્ટોતર સતનામાવલી એટલે કે સાંઈ બાબાના એકસોને આઠ નામ તો ચાલો સાંભળીએ સાંઈ બાબા અષ્ટોતર સતનામાવલી ઓમ શ્રી સાંઈનાથાય નમ ઓમ લક્ષ્મીનારાયણાય નમઃ ॐ कृष्णरामशिवमारुत्यादिरूपाय नमः ॐ शेषशायिने नमः ॐ गोदावरीतटसिरडिवासिने नमः ॐ भक्तहृदयालयाय नमः ॐ शद्रनीलाय नमः ॐ पूतावाशाय नमः ॐ भूतभविष्यद्वावर्जिताय नमः ॐ कालातीताय नमः ॐ कालाय नमः ॐ कालकालाय नमः ॐ कालदर्पनमनाय नमः ॐ मृत्युञ्जमयाय नमः ॐ अमर्त्याय नमः ॐ मर्त्याभयप्रदाय नमः ॐ जीवाधाराय नमः ॐ शाराय नमः ॐ प क्तावशमर्थ्याय नमः ॐ भोक्तावनप्रतिज्ञाय नमः ॐ अन्नवस्त्रदाय नमः ॐ आरोग्यक्षेमदाय नमः ॐ धनमाङ्गल्यप्रदाय नमः ॐ्दिसिद्धिदाय नमः ॐ पुत्रमित्रकलत्रबन्धुदाय नमः ॐ योगक्षेमवाहाय नमः ॐ आमर्द्यावन्दाय नमः ॐ मार्गबन्धवे नमः ॐ भुक्तिमुक्तिस्वर्गप्रदाय नमः ॐ प्रियाय नमः ॐ प्रीतिवर्धनाय नमः ॐ अन्तर्यामिने नमः ॐ सच्चिदात्मने नमः ॐ नित्यानन्दाय नमः ॐ परमसुखदाय नमः ॐ परमेश्वराय नमः ॐ परब्रह्मणे नमः ॐ परमात्मने नमः ॐ ज्ञानस्वरूपिणे नमः ॐ जगतः प्रीते नमः ॐ भक्तानामातृदातृपितामहाय नमः ॐ भक्ताभयप्रदाय नमः ॐ भक्तपराधीनाय नमः ॐ भक्तानुग्रहकातराय नमः ॐ शरणागतवत्सलाय नमः ॐ भक्तिशक्तिप्रदाय नमः ॐ ज्ञानवैराग्यदाय नमः ॐ प्रेमप्रदाय नमः ॐ संशय हृदय नमः ॐ हृदयग्रन्थिभेदकाय नमः ॐ कर्वध्वसीने नमः ॐ शुद्धसत्त्वस्थिताय नमः ॐ गुणातिद्गुणात्मने नमः ॐ अनन्तकल्याणगुणाय नमः ॐ अमितपराक्रमाय नमः ॐ जैनय नमः ॐ दुर्गक्षोभ्याय नमः ॐ अपराजिताय नमः ॐ त्रिलोकेषु अविधागतये नमः ॐ अशक्त्यहिताय नमः ॐ सर्वशक्तिमुरुतये नमः ॐ स्वरूपसुन्दराय नमः ॐ सुलोचनाय नमः ॐ बहुरूपविश्वमूर्तये नमः ॐ अरूप्यवक्ताय नमः ॐ अञ्चित्याय नमः ॐ सूक्ष्माय नमः ॐ सर्वाति नमः ॐ मनोवागतीताय नमः ॐ प्रेममूर्तये नमः ॐ सुलभदुर्लभाय नमः ॐ अशायसहाय नमः ॐ अनाथनाथ दीनबन्धवे नमः ॐ शर्वभारपुत्रे नमः ॐ अर्कामने अर्कामनेकर्कमाणशुकणिने नमः ॐ पुण्यश्रवणकीर्तनाय नमः ॐ तीर्थाय नमः ॐ वासुदेवाय नमः ॐ शन्तागते नमः ॐ सत्पराणाय नमः ॐ लोकनाथाय नमः ॐ पावनादाय नमः ॐ अमृताशुवे नमः ॐ भास्करप्रभाय नमः ॐ ब्रह्मचर्यतर्पशादिसर्वव्रताय नमः ॐ सत्यधर्मपराणाय नमः ॐ सिद्धेश्वराय नमः ॐ सिद्धसङ्कल्पाय नमः ॐ योगेश्वराय नमः ॐ भगवते नमः ॐ भक्तवत्सलाय नमः ॐ सत्पुरुषाय नमः ॐ पुरुषोत्तमाय नमः ॐ सत्यतत्त्वबोधकाय नमः ॐ कामधिस्वैरिद्यशिने नमः ॐ अभेदानन्दनुभवप्रदाय नमः ॐ समशर्वमत्सम्मताय नमः ॐ श्रीदक्षिणामूर्तये नमः ॐ श्रीवेङ्कटेशरमणाय नमः ॐ अद्भुतानन्दचर्चाय नमः ॐ पप्रणातिर्हाराय नमः ॐ संसारशर्वदुःशर्कराय नमः ॐ सर्ववित्सेमुखाय नमः ॐ सर्वार्थबहिस्थिताय नमः सर्वमङ्गलकाराय नमः ॐ सर्वापिष्टप्रदाय नमः ॐ समरशन् मार्गस्थापनाय नमः ઓમ શ્રી સમર્થ શુદ્ધ ઋષા સાયનાથાય નાથાઇ નઈ અષ્ટોતર શતનામાવલી સમાપ્ત મને આશા છે કે તમને આ વિડીયો જરૂર પસંદ આવ્યો હશે વિડીયો સંપૂર્ણ સાંભળવા બદલ ધન્યવાદ